इयम आकाशवाणी। संप्रति वार्ताः श्रूयन्ताम्। प्रवाचकः रूपलाल शर्मा। आदौ मुख्य वार्ताः। भारतस्य अध्यक्षतायां प्रथम G20 शेरपा उपवेशनम् उदयपुर राजस्थाने आरब्धम्। गुजरात राज्ये द्वितीय चरणस्य निर्वाचनार्थं श्वः मतदानं भविष्यति। केन्द्रीय वित्तमन्त्री निर्मला सीतारमणः श्वः नवदेहल्यां राजस्व गुप्तचर निदेशालयस्य 65वें स्थापना दिवस समारोहस्य उद्घाटनं करिष्यति। अपि च नौसेना दिवसः अद्य आयोज्यते। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रोक्तं यत् नौसेना विकट परिस्थितौ मानवीय कार्य सम्पादने नितान्तं दक्षता युक्ता वर्तते। अथ वार्ताः विस्तरेण। भारतस्य अध्यक्षतायां प्रथम G20 शेरपा उपवेशनम् उदयपुर राजस्थाने आरब्धम्। भारतस्य पक्षतः G20 शेरपा अमिताभ कांतः उपवेशनस्य अध्यक्षताम् अकरोत्। तत्र वार्ताहरान् असूचयन् श्रीकांतः अकथयत् यत् भारतेन अध्यक्षता एतादृशे काले समानुप्राप्ता यदा विश्वे भूराजनैतिक निर्धनतादि समस्याः व्यापक रूपेण सन्ति, परन्तु भारतदेशः समीचीनतया सर्वाणि संकटानि अपकरिष्यति तथा च सर्वेषां देशानां समीचीनतया मार्गदर्शनमपि विधास्यति। गुजरात निर्वाचनम्। तत्र गुजरात राज्ये द्वितीय चरणस्य निर्वाचनार्थं श्वः मतदानं भविष्यति। अहमदाबाद वडोदरा गांधीनगर समेतानां 14 जनपदानां 93 आसनेभ्यः प्रातः 8 सायं 5 यावत् मतदानं भविष्यति। 71 महिला प्रत्याशिभिः सह 33.8 प्रत्याशिनः निर्वाचने प्रत्याशित्वेन सन्ति। उभयोः चरणयोः मतगणना दिसम्बर मासस्य 8 दिनांके भविष्यति। वार्ताहरानुसारं निर्वाचनायोगः शान्तिपूर्ण मतदानाय समुचित प्रबन्धान् करोति। केन्द्रीय वित्तमन्त्री निर्मला सीतारमणः श्वः नवदेहल्यां राजस्व गुप्तचर निदेशालयस्य 65वें स्थापना दिवस समारोहस्य उद्घाटनं करिष्यति। अस्मिन् अवसरे सा भारते अवैधरूपेण वस्तु नयन आनयनम् आदि कार्य समाख्या 21-22 वर्षयोः वर्तमान संस्करणमपि प्रस्तोष्यति। अन्ताराष्ट्रिय संघटनैः सह एशिया प्रशान्त क्षेत्रे विद्यमानानि 22 शुल्क प्रशासनानि अपि एतस्मिन् आयोजने आमन्त्रितानि सन्ति। अद्य नौसेना दिवसः आयोज्यते। नौसेना दिवसस्य उपलक्ष्ये अद्य नौसेनाध्यक्षः आर हरिकुमारः अकथयत् यत् भारतीय नौसेनायाः उद्देश्यं भारते निर्मितोपकरणैः भारतस्य सुरक्षार्थं सदैव कटिबद्धता इत्यस्ति, येन च आत्मनिर्भर भारताभियानमपि दृढं भविष्यति। अद्यतन दिवसस्य इदं वैशिष्ट्यं वर्तते यत् 171वें शताब्दे पाकिस्तानेन सह युद्धे भारतीय नौसेनया विशिष्टं कार्यं कृतम्। तदर्थमेव अयं दिवसः नौसेनायाः सम्माननार्थं आयोज्यते। तात्कालिके युद्धे भारतीय नौसेनया पाकिस्तान सेनायाः PNS खैबर समेताः 4 युद्धपोताः निमज्जिताः आसन्। अपि च शताधिकाः पाकिस्तान नौसैनिकाः अपि तस्मिन् युद्धे हताः आसन्। तदर्थमेव दिवसोऽयं नौसेनायाः
समुद्रीय उपलब्धि संस्मरणस्य तस्याः भूमिका आविष्करणस्य च दिवसो वर्तते। नौसेनाध्यक्षेण आर हरिकुमारेण कथितं यत् 3000 अग्निवीराणां प्रथमः समूहः नौसेनायां सद्यैव सम्मेलितः अस्ति, यत्र च 140,300 महिला नाविकाः अपि सन्ति। तेन इदमपि प्रोक्तं यत् भारतीय नौसेना स्वदेशी प्रौद्योगिक्याः विकासे ध्यान केन्द्रितं कुरुते। अनेन भारतदेशः उपकरण विषये अपि आत्मनिर्भरः भविष्यति। प्रधानमन्त्रिणा श्रीमोदिना अस्मिन् अवसरे नौसेनायाः प्रशंसा कृता, अपि च नौसेनाकर्मिभ्यः तेषां कुटुम्बजनेभ्यश्चापि वर्धापनानि प्रदत्तानि। प्रधानमन्त्रिणा इदमपि प्रोक्तं यत् भारतीय नौसेनायाः इदं वैशिष्ट्यमपि वर्तते यत् आह्वानकाले इयं समीचीनतया मानवीय कार्यकरणे दक्षतायुक्ता वर्तते। राष्ट्रपतिः द्रौपदी मुर्मुः अकथयत् यत् भारतीयान्तरिक्ष अनुसन्धान परिषदः श्रीहरिकोटा प्रक्षेपक केन्द्रम् अनुदिनं नवीन कीर्तिमानं स्थापयति। राष्ट्रपतिः अद्य पोरंकी विजयवाड़ा आन्ध्रप्रदेशस्य द्विदिवसीय यात्रावसरे विजयवाड़ां प्राप्नोत्। राज्यपालेन विश्वभूषण हरिचन्दनेन, मुख्यमन्त्रिणा च वाईएस जगनमोहन रेड्डी वर्येण च तस्याः आतिथ्यं स्वीकृतम्। राष्ट्रपतिः श्वः श्री पद्मावती महिला विश्वविद्यालयमपि गमिष्यति, यत्र सा छात्रैः संकाय प्रमुखैः विशिष्टोपलब्धि सम्पन्न महिलाभिश्च सह अपि वार्तालापं विधास्यति। अद्य देहली नगर निगमस्य सर्वेषां 50,200 आसनेभ्य मतदानम् अभवत्। देहली निर्वाचन आयोगस्य सूचनानुसारं मतदान प्रक्रियाकाले कुतश्चिदपि अप्रिय घटनायाः सूचना नास्ति। नगर निगम निर्वाचने 49,13 प्रत्याशिनां कृते 44,1 कोटि मतदातारः स्वीय मतस्य दानं कृतवन्तः। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ newsonair चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। विदेशमन्त्री डॉ सुब्रह्मण्य जयशंकरः श्वः नवदेहल्यां जर्मनी देशस्य विदेशमन्त्रिणा एनेलिला बेरबॉक इत्यमुना सह उपवेशनं विधास्यति। बेरबॉक वर्यः अस्य मासस्य 5-6 च दिनांके भारतस्य आधिकारिक यात्रायाम् अस्ति। विदेशमन्त्रालयः असूचयत् यत् उभौ अपि नेतारौ विभिन्नेषु द्विपक्षीय विषयेषु चर्चां विधास्यतः। महाराष्ट्रस्य मुख्यमंत्री एकनाथ सिंधे अपि च उपमुख्यमंत्री देवेन्द्र फडणवीसश्च समृद्धि एक्सप्रेस वे द्रुत महामार्गस्य निरीक्षणम् अकुरुताम्। दिसम्बर मासस्य 11 एतं महामार्गं प्रधानमन्त्री श्री नरेन्द्र मोदी देशाय समर्पयिष्यति। एकनाथ सिंधे अपि च देवेन्द्र फडणवीसश्च नागपुरतः शिरडी पर्यन्तं 50-50 किलोमीटर पर्यन्तं यात्रां कृतवन्तौ। विशेषतया अवधेयमिदं वर्तते यत् अस्य मार्गस्य परीक्षणार्थं उभौ अपि नेतारौ स्वयमेव कारयानं चालयित्वा आगतवन्तौ। मुख्यमंत्री एकनाथ सिंधे वार्ताहरान् सम्बोधितवान् यत् इयं परियोजना जनजीवन परिवर्तनकारिणी भविष्यति इति वार्ताः।